अधिकं स्थापयतु। अस्तु मातः। इदानीं सम्यक्। अस्तु, मध्याह्नभोजने चिन्तयन्ति श्रुणोति वा? अस्तु मातः। मध्याह्नभोजने क्वथितं करोतु, सारः, आलुकं चिन्तयन्ति। आं मातः। श्रुणोति वा न वा? अस्तु मातः। आं मातः। माषापूपमपि किञ्चित् पायसमपि करोतु। अस्तु मातः। अस्तु, अहं किञ्चित् विश्रामं स्वीकृत्य चिन्तयन्ति। अस्तु मातः। अहं किञ्चित् विश्रामं स्वीकृत्य आगमिष्यामि। भवती पाक्यं समाप्य गृहं, पात्रं, वस्त्रं सर्वं प्रक्षालयतु। चिन्तयन्ति। अस्तु मातः। शृणोतु। अस्तु मातः। अस्तु मातः। अस्तु। हे कृष्ण, माधव, कृष्ण, कृष्णस्य वेणुगानं श्रूयते। तत्र गत्वा तं द्रष्टुम् इच्छामि। श्वशोः अनुमति प्राप्य अत्र गमिष्यामि। हे मातः, मातः, किं? कृष्णस्य वेणुगानं श्रूयते। तत्र गत्वा तं द्रष्टुम् इच्छामि। तत्र गत्वा शीघ्रमेव आगमिष्यामि। भवत्याः अनुमतिः आवश्यकी। चिन्तयन्ति। किं वदसि त्वं? भवती एका कुटुम्बस्त्री इति विस्मृत्य वदति वा? गृहे बहूनि कार्याणि सन्ति। मम आरोग्यमपि सम्यक् नास्ति। भवत्या एव सर्वं करणीयं खलु? शीघ्रमेव आगमिष्यामि मातः। न जाने, कार्यं करोतु। शीघ्रम् आगमिष्यामि न, कार्यं पश्यतु। कृष्ण, कृष्ण, गोविन्द, कृष्ण, कृष्ण, हे कृष्ण,
चिन्तयन्ति वत्से किम् अभवत् चिन्तयन्ति वत्से ओह कोऽपि अस्ति वा कृपया सहायं करोतु कोऽपि अस्ति वा कोऽपि अस्ति वा सहायं करोतु हे कृष्ण आगच्छतु सहायं करोतु पश्यतु पश्यतु चिन्तयन्ति वत्से भवत्याः स्नुषा संसारसागरात् मोक्षं प्राप्तवती अहो चिन्तयन्ति रोदनं मा कुरु मां द्रष्टुं मया सह रासलीलायां भागं स्वीकर्तुम् अशक्ता आसीत् इति कारणात् सा अतीव दुःखम् अनुभूतवती समानसमये मम वेणुगाने निमग्ना सा अतीव सन्तोषमपि अनुभूतवती सुखदुःखयोः अतीव अनुभवनेन तया कृतं पापं पुण्यं च समानमभवत् अतः सा मोक्षं प्राप्तवती अहो सा कीदृशीं भक्तिं प्रदर्शितवती सा मम स्नुषा इति वक्तुम् अहं गर्विता अस्मि हे कृष्ण अति उत्तमम्. We can very well understand Chintayanti's state of mind on hearing Krishna's flute. When Kaustubh Kumar's beautiful music can mesmerize us so much, just imagine the Lord playing the flute. नाटकं बहु सम्यक् आसीत्. अभिनन्दनानि सर्वेषाम्.